ह्रौं ह्रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ह्रौं रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ह्रौं रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां युं ॐ स्वाहा। ॐ रौं रं ॐ श्रीं ठं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लं महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं
ह्रां युं ॐ स्वाहा ॐ रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रं ॐ श्रीं ढं ह्रीं भद्रे भद्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं ह्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं
ह्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सों गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सों गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सों गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सों गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्द परमात्मने नमः ॐ ठं भं ऐं रां युं ॐ स्वाहा।